श्री परमात्मने नमः। अथ आदित्य द्वादश नाम स्तोत्रम् ध्यानम्। एकचक्रो रथो यस्य दिव्यः कनकभूषणः समे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तेर् द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। इति श्री आदित्यद्वादशनामस्तोत्रं सम्पूर्णम्।